नारद उवाच एवं सुरादयः सर्वे ब्रह्मरुद्रपुरःसराः नोपेतुमशकन्मन्युसङ्ग्रहं सुदुरासदम् साक्षाच्छ्रीः प्रेषिता देवैर्दृष्ट्वा तन्महदद्भुतम् अदृष्टाश्रुतपूर्वत्वात् सा नोपेयाय शङ्किता प्रह्लादं प्रेषयामास ब्रह्मावस्थितमन्तिके तातप्रशमयोपेहि स्वपित्रे कुपितं प्रभुम् तथेति शनकैराजन्महाभागवतोर्भकः उपेत्य भुवि कायेन ननाम विधृताञ्जलिः स्वपादमूले पतितं तमर्भकं विलोक्य देवः कृपया परिप्लुतः स्थाप्य तच्छीर्ष्य दधात्कराम्बुजं कालाहि निर्दष्टधियां कृता भयम् सतत्करस्पर्शधुताखिलाशुभः सपद्यभिव्यक्तपरात्मदर्शनः तत्पादपद्मं हृदि निर्वृतो दधौ हृष्यत्तनुः क्लिन्नहृदश्रुलोचनः अस्तौषीद्धरिमेकाग्रमनसा सुसमाहितः प्रेमगद्गदया वाचा तन्यस्तहृदये क्षणः प्रह्लाद उवाच ब्रह्मादयः सुरगणाः मुनयोऽथ सिद्धाः सत्त्वैकतानमतयो वचसां प्रवाहैः नान्तं परस्य परतोऽप्यधुनापि यान्ति किन्तोष्टुमर्हति समे हरिरुग्रजातेः मन्ये धनाभिजनरूपतपःश्रुतौजस्तेजः प्रभावबलपौरुषबुद्धियोगाः नाराधनाय हि भवन्ति परस्य पुंसो भक्त्या तुतोष भगवान् ननु यूथपाय विप्राद्विषड्गुणयुतादरविन्दनाभपादारविन्दविमुखाच्छ्वपचं वरिष्ठम् मन्येतदर्पितमनोवचनात्मगेह प्राणः पुनाति सकलं न तु भूरिमानः नैवात्मनः प्रभुरयन्निजलाभपूर्णो मानञ्जनादविदुषः करुणो वृणीते यद्यज्जनो भगवते विदधीतमानन्तच्चात्मने प्रतिमुखस्य यथा मुखश्रीः तस्मादहं विगतविक्लव ईश्वरस्य सर्वात्मना न हि गृणामि यथा मनीषम् नीचो जया गुणविसर्गमनुप्रविष्टः पूयेत येन हि पुमाननुवर्णितेन सर्वे ह्यमी विधिकरास्तव सत्त्वधाम्नो ब्रह्मादयो वयमिवेश न चोद्विजन्तः क्षेमाय भूतय उतात्मसुखाय चास्य विक्रीडितं भगवतो रुचिरावतारैः तद्यच्छ मन्युमसुरश्च हतस्त्वयाद्यमोदेत साधुरपि वृश्चिकसर्पहत्या लोकाश्च निर्वृतिमिताः प्रतियान्तु सर्वे रूपं नृसिंहविभवाय जनाः स्मरन्ति नाहं बिभेम्यजिततेति भयानकास्य जिह्माग्निनेत्रभ्रुकुटीरभसोऽग्रदंष्ट्रात् आन्त्रस्रजः क्षतजकेसरशङ्कुकर्णान्निर्ह्रादभीतदिगिभादरिभिन्नखाग्रात् त्रस्तोऽस्म्यहं कृपणवत्सलदुस्सहोग्रसंसारचक्रकदनात् कृशतां प्रणीतः बद्धस्वकर्मभिरुषत्तमतेऽघ्रिमूलं भीतापवर्गमरणं समियाङ्कदानु यस्मात् प्रियाप्रियवियोगसुयोगजन्मशोकाग्निना सकलयोनिषु दह्यमानः दुःखौषधं तदपि दुःखमतद्धियाहं भूमन् भ्रमामि वद मे तव दास्ययोगम् सोऽहं प्रियस्य सुहृदः परदेवताया लीलाकथास्तव नृसिंहविरिञ्चगीताः अञ्जस्तराम्यनुगृणन् गुणविप्रमुक्तो दुर्गाणि ते पदयुगालयहंससङ्गः बालस्य चेह शरणं पितरौ नृसिंह आर्तस्य चागदमुदन्वति मज्जतोनौः तप्तस्य तर्पणविधिर्यदिहाञ्जसेष्टस्तद्वत्प्रभो तनुभृतान् त्वदुपासकानाम् यस्मिन् यतो यर्हि च येन यस्य यस्मै यथा यमुतयस्त्वपरः परो वा भावं करोति विकरोति पृथक् स्वभावः सञ्चोदितस्तदखिलं भवतः स्वरूपम् मायामनःसृजति कर्ममयं बलीयः कालेन चोदितगुणानुमतेन पुंसः छन्दोमयं यदजयार्पितषोडशारं संसारचक्रमजकोटितरे त्वदन्यः
सत्वं हि नित्यविजितात्मगुणस्वधाम्ना कालो वशीकृतविसृज्य विसर्गशक्तिः चक्रे विसृष्टमजयेश्वर षोडशारे निष्पीड्यमानमुपकर्ष विभो प्रपन्नम् दृष्टा मया दिवि विभोऽखिलधिष्ण्यपानामायुष्यो विभव इच्छति याञ्जनोऽयम् येऽस्मत्पितुः कुपितः स विजृम्भितभ्रूविस्फूर्जितेन लुलिताः सतुते निरस्तः तस्मादमूस्तनुभृतामहमाशिषोऽग्न्यः आयुश्रियं विभवमैन्द्रियमाविरिञ्चात् नेच्छामि ते विलुलिता गुरुविक्रमेण कालात्मनोपनयमान्निजभृत्यपार्श्वम् कुत्राशिषः श्रुतिसुखा मृगतृष्णरूपाः क्वेदं कलेवरमशेषरुजां विरोहम् निर्विद्यते न तु जनो यदपीह विद्वान् कामानलं मधुलवैश्यमयन्दुरापैः क्वाहं रजः प्रभव ईशतमोऽधिकेऽस्मिन् जातः सुरेतरकुले क्वतवानुकम्पा न ब्रह्मणो न तु भवस्य न वैरमाया यन्मेऽर्पितः शिरसि पद्मकरप्रसादः नैषा परावरमतिर्भवतो नु स्याज्जन्तोर्यथात्मसु हृदो जगतस्तथापि संसेवया सुरतरोरिव ते प्रसादः सेवानुरूप उदयो न परावरत्वम् एवं जनन्निपतितं प्रभवा हि कूपे कामाभिकाममनु यः प्रपतन् प्रसङ्गात् कृत्वात्मसात् सुरर्षिणा भगवन् गृहीतः सोऽहं कथन्नु विसृजे तव भृत्यसेवाम् मत्प्राणरक्षणमनन्तपितुर्वधं च मन्ये स्वभृत्यऋषिवाक्यमृतं विधातुम् खड्गं प्रगृह्य यदवोचदसद्विधित्सुस्त्वामीश्वरो मदपरो वतुकं हरामि एकस्त्वमेव जगदेतदमुष्य यत्त्वमाद्यन्तयोः पृथगवस्यसि मध्यतश्च सृष्ट्वा गुणव्यतिकरन् निजमाययेदन्नानेव तैरवसितस्तदनुप्रविष्टः त्वं वा इदं सदसदीश भवांस्ततोऽन्यो माया यदात्मपरबुद्धिरियं ह्यपार्था यद्यस्य जन्मनिधनं स्थितिरीक्षणं च तद्वै तदेव खलु कालवदुष्टितर्वोः न्यस्येदमात्मनि जगद्विलयाम्बुमध्ये शेषासनो निजसुखानुभवो निरीहः योगेन मीलितदृगात्मनि वीतनिद्रस्तुर्यस्थितो ननु तमोनुगुणाश्च युङ्क्षे तस्यैव ते वपुरिदन्निजकालशक्त्या सञ्चोदितं प्रकृतिधर्मिण आत्मगूढम् अम्भस्यनन्तशयनाद्विरमत्समाधेः नाभेरभूत्स्वकणिकाद्वटवन्महाब्जम् तत्सम्भवः कविरतोऽन्यदपश्यमानस्त्वां बीजमात्मनि ततं स बहिर्विचिन्वन् नाविन्ददब्दशतमप्सु निमज्जमानो जातेऽङ्कुरे कथमिहोपलभेत बीजम् सत्त्वात्मयो निरतिविस्मित आश्रितोऽब्जं कालेन तीव्रतपसा परिशुद्धभावः त्वामात्मनीश भुवि गन्धमिवातिसूक्ष्मं भूतेन्द्रियाशयमये विततं ददर्श एवं सहस्रवदनाङ्घ्रिशिरः करोरुनासास्य कर्णनयनाभरणायुधाढ्यम् मायामयं सदुपलक्षणसन्निवेशं दृष्ट्वा महापुरुषमापमुदं विरिञ्चः तस्मै भवान् हयशिरस्तनुवञ्च बिभ्रद्वेदद्रुहावतिबलौ मधुकैटभाख्यौ हत्वा न यच्छ्रुतिगणाश्च रजस्तमश्च सत्त्वं तव प्रियतमान् तनुमामनन्ति इत्थन्नृतिर्यगृषिदेव झषावतारैर्लोकान् विभावयसि हंसि जगत्प्रतीपान् धर्मं महापुरुषपासि युगानुवृत्तं छन्नः कलौ यदभवस्त्रियुगोऽथ सत्त्वम् नैतन्मनस्तव कथासु विकुण्ठनाथ सम्प्रीयते दुरितदुष्टमसाधुतीव्रम् कामातुरं हर्षशोकभयेषणार्तं तस्मिन् कथं तव गतिं विमृशामि दीनः जिह्वैकतोऽच्युत विकर्षति मा वितृप्ता शिष्णोऽन्यतस्त्वगुदरं श्रवणं कुतश्चित् घ्राणोऽन्यतश्च पलदृक् च कर्मशक्तिर्बह्व्यः सपत्न्य इव गेहपतिं लुनन्ति एवं स्वकर्मपतितं भव वैतरण्यामन्योन्यजन्ममरणाशनिभीतभीतम्
पश्यञ्जनं स्वपरविग्रहवैरमैत्रं हन्तेति पारमतिपीप्रिहि मूढसत्त्वम् कोऽन्वत्र तेऽखिलगुरो भगवन्प्रयास उत्तारणेस्य भवसम्भवलोपहेतोः मूढेषु वै महदनुग्रह आर्तबन्धो किन्तेन ते प्रियजनाननुसेवमानः नैवोद्विजे भवदुरत्ययवैतरण्यास्त्वत्तीर्थगाय नमः मृतमत्तचित्तः शोचेनुते विमुखचेतस इन्द्रियार्थमाया सुखाय भरमुद्वहतो विमूढान् प्रायेण देवमुनयः स्वविमुक्तिकामा मौनं चरन्ति विजनेन परार्थनिष्ठाः नैतान् विहाय कृपणान् विमुमुक्ष एको नान्यं त्वदस्य शरणं भ्रमतोऽनुपश्ये यन्मैथुनादिगृहमेधिसुखं हि तुच्छं कण्डूयनेन करयोरिव दुःखदुःखम् तृप्यन्ति देहकृपणा बहुदुःखभाजः कण्डूतिवन्मनसिजं विषहेत धीरः मौनव्रतश्रुततपोऽध्ययनस्वधर्मव्याख्यारहो जपसमाधय आपवर्ग्याः प्रायः परं पुरुषते त्वजितेन्द्रियाणां वार्ता भवन्त्युत न वात्र तुदाम्भिकानाम् रूपे इमे सदसति तव वेददृष्टे बीजाङ्कुराविव न चान्यदरूपकस्य युक्ताः समक्षमुभयत्र विचिन्वते त्वां योगेन वह्निमिव दारुषु नान्यतः स्यात् त्वं वायुरग्निरवनिर्वियदम्बुमात्राः प्राणेन्द्रियाणि हृदयं चिदनुग्रहश्च सर्वं त्वमेव सगुणो विगुणश्च भूमन्नान्यत्वदस्त्यपि मनोवचसा निरुक्तम् नैते गुणानुगुणिनो महदादयो ये सर्वे मनःप्रभृतयः सह देवमर्त्याः आद्यन्तवन्त उरुगाय विदन्ति हि त्वामेवं विमृश्य सुधियो विरमन्ति शब्दात् तत्त्वे मनोदर्शने दृगपि स्तुतौ च वाक्कर्मणि ह्यपि करौ श्रवणं कथायाम् संसेवया त्वयि विनेति षडङ्गया किं भक्तिं जनः परमहंसगतौ लभेत नारद उवाच एतावद्वर्णितगुणो भक्त्या भक्तेन निर्गुणः प्रह्लादं प्रणतं प्रीतो गतमन्युरभाषत श्रीभगवानुवाच प्रह्लादभद्रभद्रन्ते प्रीतोऽहन्ते सुरोत्तमा वरं वृणीष्वाभिमतं कामपूरोऽस्म्यहं नृणाम् मामप्रीणत आयुष्मन् दर्शनं दुर्लभं हि मे दृष्ट्वा मान्न पुनर्जन्तुरात्मानं तप्तुमर्हति प्रीणन्ति ह्यथमान् धीराः सर्वभावेन माधवम् श्रेयस्कामा महाभागाः सर्वेषामाशिषां पतिम् नारद उवाच एवं प्रलोभ्यमानोऽपि वरैर्लोकप्रलोभनैः एकान्तित्वाद्भगवति नैच्छत्तानसुरोत्तमः नारद उवाच भक्तियोगस्य तत्सर्वमन्तरायतयार्भकः मन्यमानो हृषीकेशं स्मयमान उवाचः प्रह्लाद उवाच मामा प्रलोभयोत्पत्त्यासक्तं कामेषु तैर्वरैः तत्सङ्गभीतो निर्विण्णो मुमुक्षुस्त्वामुपाश्रितः भृत्यलक्षणजिज्ञासुर्भक्तं कामेषु चोदयात् भवान् संसारबीजेषु हृदयग्रन्थिषु प्रभो नान्यथा तेऽखिलगुरोर्घटते करुणात्मनः नष्टदृष्टेस्तमस्यन्धे त्वं पारः पारदर्शिनः यस्त आशिष आशास्तेन स भृत्यः स वै वणिक् स वै स्वामी स वै भृत्यो गुणलुब्धौ न कामुकौ आशासानो न वै भृत्यः स्वामिन्याशिष आत्मनः न स्वामी भृत्यतः स्वाम्यमिच्छन् यो राति चाशिषः अहं त्वकामस्त्वद्भक्तस्त्वं च स्वाम्यनपाश्रयः नान्यथेहावयोरर्थो राजसेवकयोरिव यदि रासीश मे कामान् वरान् त्वं वरदर्शभ कामानां हृद्यसंरोहं भवतस्तु वृणे वरम्
इन्द्रियाणि मनः प्राणा आत्मा धर्मो धृतिर्मतिः ह्रीश्रीस्तेजस्मृतिः सत्यं येषान्नश्यन्ति जन्मना विमुञ्चति यदा कामान् मानवो मनसि श्रितान् तर्ह्येव पुण्डरीकाक्षनभवायावकल्पते नारदेनोपदिष्टं मे तव मन्त्रमिमं स्मरे ॐ नमो भगवते तुभ्यं पुरुषाय महात्मने हरयेद्भुतसिंहाय ब्रह्मणे परमात्मने। श्रीनृसिंह उवाच नैकान्तिनो मे मयि जात्विहाशिष आशासते मुत्र तथा भवादृशाः तथापि मन्वन्तरमेतदत्र दैत्येश्वराणामनुभुङ्क्ष्व भोगान् कथामदीया जुषमाणः प्रियास्त्वमावेश्य मामात्मनि सन्तमेकम् सर्वेषु भूतेष्वधियज्ञमीशं यजस्व योगेन च कर्म हिन्वन् भोगेन पुण्यं कुशलेन पापं कलेवरं कालजवेन हित्वा कीर्तिं विशुद्धां सुरलोकगीतां विताय मामेष्यसि मुक्तबन्धः ययेतत्कीर्तयेन्मह्यं त्वया गीतमिदं नरः त्वाञ्च माञ्च स्मरन् काले कर्मबन्धाद्विमुच्यते। प्रह्लाद उवाच वरं वरय एतत्ते वरदेशान्महेश्वर यदनिन्दत्पिता मे त्वामविद्वांस्तेज ऐश्वरम् बद्धामरशाशयः साक्षात् सर्वलोकगुरुं प्रभुं भ्रातृहेति मृषा दृष्टिस्त्वद्भक्ते मयि चाघवान् तस्मात् पिता मे पूयेत दुरन्ताद्दुस्तरादघात् पूतस्ते पाङ्गसन्दृष्टस्तदा कृपणवत्सल। श्रीभगवानुवाच त्रिसप्तभिः पिता पूतः पितृभिः सहते नघ यत्साधोऽस्य कुले जातो भवान् वै कुलपावनः यत्र यत्र च मद्भक्ताः प्रशान्ताः समदर्शिनः साधवः समुदाचारास्ते पूयन्तेऽपि कीकटान् सर्वात्मना न हिंसन्ति भूतग्रामेषु किञ्चन उच्चावचेषु दैत्येन्द्रमद्भावेन गतस्पृहाः भवन्ति पुरुषा लोके मद्भक्तास्त्वामनुव्रताः भवान् मे खलु भक्तानां सर्वेषां प्रतिरूपधृक् कुरु त्वं प्रेतकार्याणि पितुः पूतस्य सर्वशः मदङ्गस्पर्शनेनाङ्गलोकान् यास्यति सुप्रजाः पित्र्यञ्च स्थानमातिष्ठ यथोक्तं ब्रह्मवादिभिः मय्यावेश्य मनस्तात कुरु कर्माणि मत्परः। नारद उवाच प्रह्लादोऽपि तथा चक्रे पितुर्यत्साम्परायिकम् यथाह भगवान् राजन्नभिषिक्तो द्विजोत्तमैः प्रह्लादस्तु तथा कार्षीद्राज्यन्निहतकण्टकम् प्रसादसुमुखं दृष्ट्वा ब्रह्मा नरहरिं हरिं स्तुत्वा वाग्भिः पवित्राभिः प्राह देवादिभिर्वृतः। ब्रह्मोवाच देवदेवाखिलाध्यक्षभूतभावनपूर्वज दिष्ट्या ते निहतः पापो लोकसन्तापनोऽसुरः योऽसौ लब्धवरो मत्तो न वध्यो मम सृष्टिभिः तपो योगबलोन्नद्धः समस्तनिगमानहन् दिष्ट्यास्य तनयः साधुर्महाभागवतोर्भकः त्वया विमोचितो मृत्योर्दिष्ट्या त्रातस्त्वयाधुना एतद्वपुस्ते भगवन् ध्यायतः प्रयतात्मनः सर्वतो गोप्तृसन्त्रासान् मृत्योरपि जिघांसतः। श्रीभगवानुवाच मैवं विधोऽसुराणान्ते प्रदेयः पद्मसम्भव वरः क्रूरनिसर्गाणामहीनाममृतं यथा। नारद उवाच इत्युक्त्वा भगवान् राजन् ततश्चान्तर्दधे हरिः अदृश्यः सर्वभूतानां पूजितः परमेष्ठिना ततः सम्पूज्य विधिवद्ववन्दे परमेष्ठिनम्।
भवं प्रजापतीन् देवान् प्रह्लादो भगवत्कलाः ततः काव्यादिभिः सार्धं मुनिभिः कमलासनः दैत्यानां दानवानां च प्रह्लादमकरोत्पत्तिम् प्रतिनन्द्य ततो देवाः प्रयुज्य परमाशिषः स्वधामानि ययूराजन् ब्रह्माद्याः प्रतिपूजिताः एवं तौ पार्षदौ विष्णोः पुत्रत्वं प्रापितौ दितेः हृदि स्थितेन हरिणा वैरभावेन तौ हतौ पुनस्तौ पूर्वशापेन राक्षसौ तौ बभूवतुः कुम्भकर्णदशग्रीवौ हतौ तौ रामविक्रमैः शयानौ युधिनिर्भिन्नहृदयौ रामसायकैः तच्चित्तौ जहतुर्देहं यथा प्राक्तनजन्मनि तावेवाद्य पुनर्जातौ शिशुपालकरूषजौ हरौ वैरानुबन्धेन पश्यतस्ते समीयतुः येनः पूर्वकृतं यत्तद्राजानः कृष्णवैरिणः जहुस्तेऽन्ते तदात्मानः कीटाः पेशस्कृतो यथा यथा भगवतो भक्त्या परमयाभिधाम् नृपाश्चैद्यादयः साम्यं हरेस्तच्चिन्तया ययुः आख्यातं सर्वमेतत्ते यन्मां त्वं परिपृष्टवान् दमघोषसुतादीनां हरेः साम्यमपि द्विषाम् एषा ब्रह्मण्यदेवस्य कृष्णस्य च महात्मनः अवतारकथा पुण्यावधो यत्रादिदैत्ययोः प्रह्लादस्यानुचरितं महाभागवतस्य च भक्तिर्ज्ञानं विरक्तिश्च याथात्म्यं चास्य वै हरेः सर्गस्थित्यप्ययेषस्य गुणकर्मानुवर्णनम् परावरेषां स्थानानां कालेन व्यत्ययो महान् धर्मो भागवतानां च भगवान् येन गम्यते आख्यानेऽस्मिन् समाख्यातमाध्यात्मिकमशेषतः य एतत् पुण्यमाख्यानं विष्णोर्वीर्योपबृंहितम् कीर्तयेच्छ्रद्धया श्रुत्वा कर्मपाशैर्विमुच्यते एतद्य आद्यपुरुषस्य मृगेन्द्रलीलान् दैत्येन्द्रयूथपवधं प्रयतः पठेत दैत्यात्मजस्य च सतां प्रवरस्य पुण्यं श्रुत्वानुभावमकुतो भयमेति लोकम् यूयनृलोके बत भूरिभागालोकं पुनाना मुनयोति यान्ति येषां गृहाणा वसतीति साक्षाद्गूढं परं ब्रह्म मनुष्यलिङ्गम् स वा अयं ब्रह्म महद्विमृग्यं कैवल्यनिर्वाणसुखानुभूतिः प्रियः सुहृद्वः खलु मातुलेय आत्मार्हणीयो विधिकृद्गुरुश्च न यस्य साक्षाद्भवपद्मजादिभिरूपं धिया वस्तुतयोपवर्णितम् मौनेन भक्त्योपशमेन पूजितः प्रसीदतामेष स सात्वतां पतिः नारद उवाच स एष भगवान् राजन् अकरोद् विततं यशः पुरा रुद्रस्य देवस्य मयेनानन्तमायिना राजोवाच कस्मिन् कर्मणि देवस्य यशो भूज्जगदीशितुः यथा चोपचिता कीर्तिः कृष्णेनानेन कथ्यताम् नारद उवाच निर्जिता असुरा देवैर्युध्यनेनोपबृंहितैः मायिनां परमाचार्यं मयं शरणमाययुः स निर्ममे पुरस्तिस्रो हैमरोऽप्यायसीर्विभुः दुर्लक्ष्यापायसंयोगा दुर्वितर्क्यपरिच्छदाः ताभिस्ते सुरसेनान्यो लोकान् त्रींसेश्वरान् नृप स्मरन्तो नाशयाञ्चक्रुः पूर्ववैरमलक्षिताः ततस्ते सेश्वरा लोका उपासाद्येश्वरं विभो त्राहि नस्तावकान् देवविनष्टान् त्रिपुरालयैः अथानुगृह्य भगवान् मा भैष्टेति सुरान् विभुः शरन्धनुषि सन्धाय पुर्यामस्त्रं व्यमुञ्चत ततोऽग्निवर्णा इषव उत्पेतुः सूर्यमण्डलात् यथा मयूखसन्दोहा नादृश्यन्त पुरो यतः
तैः सृष्टा व्यसवः सर्वे निपेतुस्त्रिपुरौकसः तानानीय महायोगैर्मयः कूपरसे क्षिपत् सिद्धामृतरसस्पृष्टा वज्रसारा महौजसः उत्तस्थुरमेघदलनाद्वैद्युता इव वह्नयः विलोक्य भग्नसङ्कल्पं विमनस्कं वृषध्वजम् तदायं भगवान् विष्णुस्तत्रोपायमकल्पयत् वत्स आसीत्तदा ब्रह्मा स्वयं विष्णुरयं हि गौः प्रविश्य त्रिपुरं काले रसकूपामृतं पपौ ते सुराह्यपि पश्यन्तो नन्यषेधन्विमोहिताः तद्विज्ञाय महायोगी रसपालानिदं जगौ स्मयन् विशोकः शोकार्तान् स्मरन् दैवगतिं च ताम् देवोऽसुरो नरोऽन्यो वा नेश्वरोऽस्तीह कश्चन आत्मनोऽन्यस्य वादिष्टं दैवेनापोहितुं द्वयोः अथासौ शक्तिभिः स्वाभिः शम्भोः प्राधनिकं व्यधात् धर्मज्ञानविरक्त्यादितपो विद्याक्रियादिभिः रथं सूतं ध्वजं वाहन् धनुर्वर्मशरादियत् सन्नद्धो रथमास्थाय सशरन् धनुराददे शरन् धनुषि सन्धाय मुहूर्ते भिजितीश्वरः भगवत्तेजसा गुप्तो ददाह त्रिपुरं नृप दिवि दुन्दुभयो नेदुर्विमानशतसङ्कुले देवर्षिपितृसिद्धेशा जयेति कुसुमोत्करैः अवाकिरञ्जगुरहृष्टा ननृतुश्चाप्सरो गणाः एवं दग्ध्वा पुरस्तिस्रो भगवान् पुरः नृप ब्रह्मादिभिस्तूयमानस्वधाम प्रत्यपद्यत एवं विधान्यस्य हरे स्वमायया विडम्बमानस्य नृलोकमात्मनः वीर्याणि गीतान्यशिभिर्जगद्गुरोर्लोकान् पुनानान्यपरं वदामि किम् श्रीशुक उवाच श्रुत्वेहितं साधुसभासभाजितं महत्तमाग्रण्य उरुक्रमात्मनः युधिष्ठिरो दैत्यपतेर्मुदान्वितः पप्रच्छ भूयस्तनयं स्वयंभुवः युधिष्ठिर उवाच भगवन् श्रोतुमिच्छामि नृणां धर्मं सनातनं वर्णाश्रमाचारयुतं यत्पुमान् विन्दते परम् भवान् प्रजापतेः साक्षादात्मजः परमेष्ठिनः सुतानां सम्मतो ब्रह्मन् तपोज्ञानसमाधिभिः नारायणपरा विप्रा धर्मं गुह्यं यथा विदुः करुणाः साधवः शान्तास्त्वद्विधान तथा परे नारद उवाच नत्वा भगवते जायलोकानां धर्महेतवे वक्ष्ये सनातनं धर्मं नारायणमुखाच्छ्रुतम् योऽवतीर्यात्मनोंशेन दाक्षायण्यान् तु धर्मतः लोकानां स्वस्तयेऽध्यास्ते तपो बदरिकाश्रमे धर्ममूलं हि भगवान् सर्ववेदमयो हरिः स्मृतिश्च तद्विदां राजन् येन चात्मा प्रसीदति सत्यं दया तपः शौचं तितिक्षेक्षा शमोदमः अहिंसा ब्रह्मचर्यं च त्यागः स्वाध्याय आर्जवम् सन्तोषः समदृक्सेवा ग्राम्येहोपरमशनैः नृणां विपर्ययेहेक्षा मौनमात्मविमर्शनम् अन्नाद्यादेः संविभागो भूतेभ्यश्च यथार्हतः तेष्वात्मदेवता बुद्धिः सुतरान् नृषु पाण्डव श्रवणं कीर्तनं चास्य स्मरणं महताङ्गतेः सेवेज्यावनतिः सख्यं दास्यमात्मसमर्पणम् नृणामयं परो धर्मः सर्वेषां समुदाहृतः त्रिंशल्लक्षणसंयुक्तः सर्वात्मा येन तुष्यति संस्कारा यद्यविच्छिन्ना सद्विजो वैदिकादयः इज्याध्ययनदानानि विहितानि द्विजन्मनाम् जन्मकर्मावदातानां क्रियाश्च निगमोदिताः विप्रस्याध्यापनादीनि ततोऽन्यस्या परिग्रहः
राज्ञो वृत्तिः प्रजागोप्तुरविप्राद्वाकरादिभिः वैश्यस्तु वार्तावृत्तिः स्यान्नित्यं ब्रह्मकुलानुगः शूद्रस्य द्विजशुश्रूषा वृत्तिश्च स्वामिनो भवेत् वार्ता विचित्रशालीनं व्यायावर्यं शिलोञ्छनम् विप्रवृत्तिश्चतुर्धेयं श्रेयसी चोत्तरोत्तरा जघन्योनोत्तमां वृत्तिमनापदि भजेन्नरः ऋतेराजन्यमापत्सु सर्वेषामपि सर्वशः ऋतामृताभ्यां जीवेत मृतेन प्रमृतेन वा सत्यानृताभ्यां जीवेत नश्ववृत्त्या कथञ्चन ऋतमुञ्छशिलं प्रोक्तममृतं यदयाचितं मृतं तु नित्ययाञ्चा स्यात् प्रमृतं कर्षणं स्मृतं सत्यानृतं तु वाणिज्यं श्ववृत्तिर्नीचसेवनम् वर्जयेत्तां सदा विप्रो राजन्यश्च जुगुप्सिताम् सर्ववेदमयो विप्रः सर्वदेवमयो नृपः शमोदमस्तपः शौचं सन्तोषः क्षान्तिरार्जवम् दानन्दयाच्युतात्मत्वं सत्यं च ब्रह्मलक्षणम् शौर्यं वीर्यं धृतिस्तेजस्त्याग आत्मजयः क्षमा ब्रह्मण्यता प्रसादश्च रक्षा च क्षत्रलक्षणम् देवगुरुवार्यगो भक्तिस्त्रिवर्गपरितोषणम् आस्तिक्यमुद्यमो नित्यं नैपुण्यं वैश्यलक्षणम् शूद्रस्य सन्नतिः शौचं सेवा स्वामिन्यमायया अमन्त्रयज्ञो ह्यस्तेयं मौढ्यङ्गो विप्ररक्षणम् स्त्रीणां तु पतिदेवानां तच्छुश्रूषानुकूलता तद्बन्धुष्वनुवृत्तिश्च नित्यं तद्व्रतधारणम् सम्मार्जनोपलेपाभ्यां गृहमण्डनवर्तनैः स्वयं च मण्डिता नित्यं परिमृष्टपरिच्छदा कामैरुच्चावचैः साध्वी प्रश्रयेण दमेन च वाक्यैः सत्यैः प्रियैः प्रेम्णा काले काले भजेत्पतिम् सन्तुष्टा लोलुपा दक्षा धर्मज्ञा प्रियसत्यवाक् अप्रमत्ता शुचिस्निग्धा पतिं त्वपतितं भजेत् या पतिं हरिभावेन भजेत् श्रीरिव तत्परा हर्यात्मना हरेर्लोके पत्या श्रीरिव मोदते वृत्तिः संकरजातीनां तत्तत्कुलकृता भवेत् अचौराणामपापानामन्त्यजान्तेवसायिनाम् प्रायस्वभावविहितो नृणां धर्मो युगे युगे वेददृग्भिः स्मृतो राजन् प्रेत्यचेह च शर्मकृत् वृत्त्या स्वभावकृतया वर्तमानः स्वकर्मणि हित्वा स्वभावजं कर्म शनैर्निर्गुणतामियात् उप्यमानं मुहुः क्षेत्रं स्वयं निर्वीर्यतामियात् न कल्पते पुनः सूत्यै उक्तं बीजं च नश्यति एवं कामाशयं चित्तं कामानामतिसेवया विरज्येत यथा राजन्नाग्निवत् कामबिन्दुभिः यस्य यल्लक्षणं प्रोक्तं पुंसो वर्णादिव्यञ्जकम् यद्यन्यत्रापि दृश्येत तत्तेनैव विनिर्दिशेत् नारद उवाच ब्रह्मचारी गुरुकुले वसेद्दान्तो गुरोर्हितम् आचरेद्दासवन्नीचो गुरौ सुदृढसौहृदः सायं प्रातरुपासीत गुरुवग्न्यर्कसुरोत्तमान् सन्ध्ये उभे च यतवाग्जपन् ब्रह्मसमाहितः छन्दांस्यधीयेत गुरोराहूतश्च सुयन्त्रितः उपक्रमे वसाने च चरणौ शिरसा नमेत् मेखलाजिनवासांसि जटादण्डकमण्डलून् बिभ्र्यादुपवीतं च दर्भपाणिर्यथोदितम् सायं प्रातश्चरेद्भैक्ष्यं गुरवे तन्निवेदयेत् भुञ्जीत यद्यनुज्ञातो नो चेदुपवसेत् क्वचित् सुशीलोमितभुग्दक्षः श्रद्दधानो जितेन्द्रियः यावदर्थं व्यवहरे स्त्रीषु स्त्रीनिर्जितेषु च
वर्जयेत् प्रमदागाथामगृहस्थो बृहद्व्रतः इन्द्रियाणि प्रमाथीनि हरन्त्यपि यतेर्मनः केशप्रसाधनोन्मर्दस्नपनाभ्यञ्जनादिकम् गुरुस्त्रीभिर्युवतिभिः कारयेन्नात्मनो युवा नन्वग्निः प्रमदानामघृतकुम्भः पुमान्यतः सुतामपि रहो जह्यादन्यदा यावदर्थकृत् कल्पयेदात्मनो यावदाभासमिदमीश्वरः द्वैतं तावन्न विरमेत्ततो ह्यस्य विपर्ययः एतच्चान्यद्गृहस्थस्य समाम्नातं यतेरपि गुरुवृत्तिर्विकल्पेन गृहस्थस्यर्तुगामिनः अञ्जनाभ्यञ्जनोन्मर्दस्त्र्यवलेपामिषं मधु स्रग्गन्धलेपालङ्कारांस्त्यजेयुर्ये धृतव्रताः उषित्वैवं गुरुकुले द्विजोधीत्यावबुध्य च त्रयीं साङ्गोपनिषदं यावदर्थं यथा बलम् दत्त्वा वरमनुज्ञातो गुरोः कामं यदीश्वरः गृहं वनं वा प्रविशेत् प्रव्रजेत् तत्र वा वसेत् अग्नौ गुरावात्मनि च सर्वभूतेष्वधोक्षजम् भूतैः स्वधामभिः पश्येदप्रविष्टं प्रविष्टवत् एवं विधो ब्रह्मचारी वानप्रस्थो यतिर्गृही परं विन्दति विज्ञानं परं ब्रह्माधिगच्छति वानप्रस्थस्य वक्ष्यामि नियमान् मुनिसम्मतान् यानातिष्ठन्मुनिर्गच्छेदृशिलोकमिहाञ्जसा न कृष्टपच्यमश्नीयादकृष्टं वाप्यकालतः अग्निपक्वमथामं वा अर्कपक्वमुताहरेत् वन्यैश्चरुपुरोडाशान् निर्वपेत् कालचोदितान् लब्धेन वेन वान्नाद्ये पुराणं तु परित्यजेत् अग्न्यर्थमेव शरणमुटजं वाद्रिकन्दरम् श्रयेत हिमवाग्निवर्षार्कातपनान् स्वयम् केशरोमनखश्मश्रुमलानि जटिलो दधत् कमण्डल्वजिने दण्डवल्कलाग्निपरिच्छदान् चरेद्वने द्वादशाब्दानष्टौ वा चतुरो मुनिः द्वावेकं वा यथा बुद्धिर्न विपद्येत कृच्छ्रतः यदा कल्पस्वक्रियायां व्याधिभिर्जरयाथवा आन्वीक्षिक्याञ्च विद्यायां कुर्यादनशनादिकम् आत्मन्यग्नीन् समारोप्य सन्न्यस्याहं ममात्मताम् कारणे शून्यसेत् सम्यक् सङ्घातं तु यथार्हतः खेखानि वायौ निःश्वासान् तेजस्यूष्माणमात्मवान् अप्स्वसृक्श्लेष्मपूयानि क्षितौ शेषं यथोद्भवम् वाचमग्नौ स वक्तव्यमिन्द्रे शिल्पङ्करावपि पदानि गतिभिर्विष्णौ रत्योपस्थं प्रजापतौ मित्रे पायुं विसर्गं च यथास्थानं विनिर्दिशेत् दिक्षु श्रोत्रं सनादेन स्पर्शेनाध्यात्मनि त्वचम् रूपाणि चक्षुषा राजन् ज्योतिष्यभिनिवेशयेत् अप्सु प्रवेशयेज्जिह्वाङ्घ्रेयैर्घ्राणं क्षितौ न्यसेत् मनो मनोरथैश्चन्द्रे बुद्धिं बोध्यैः कवौ परे कर्माण्यध्यात्मना रुद्रे यदहं सम्मताः क्रियाः सत्त्वेन चित्तं क्षेत्रज्ञे गुणैर्वैकारिकं परे अप्सु क्षितिमपो ज्योतिष्यदो वायौ नभस्यमुम् कूटस्थे तच्च महति तदव्यक्तेऽक्षरे तु तत् इत्यक्षरतयात्मानं चिन्मात्रमवशेषितम् ज्ञात्वा द्वयोऽथ विरमेद्दग्धयोनिर्यथानलः नारद उवाच कल्पस्त्वेवं परिव्रज्य देहमात्रावशेषितः ग्रामैकरात्रविधिना निरपेक्षश्चरेन्महीम् बिभ्र्याद्यद्यसौ वासः कौपीनाच्छादनं परम् त्यक्तन्नलिङ्गदण्डाभ्यामन्यत्किञ्चिदनापदि एक एव चरेद्भिक्षुरात्मा रामो न पाश्रयः
सर्वभूतसुहृच्छान्तो नारायणपरायणः पश्येदात्मन्यदो विश्वं परे सदसतो द्वये आत्मानं च परं ब्रह्म सर्वत्र सदसन्मये सुप्तप्रबोधयोः सन्धावत्मनो गतिमात्मदृक् पश्यन् बन्धं च मोक्षं च मायामात्रं न वस्तुतः नाभिनन्दे ध्रुवं मृत्युमध्रुवं वा स्वजीवितं कालं परं प्रतीक्षेत भूतानां प्रभवाप्ययम् नासच्छास्त्रेषु सज्जेत नोपजीवेत जीविकाम् अतिवादान् त्यजेत् तर्कान् पक्षं कञ्चिन्न संश्रयेत् न शिष्याननुबध्नीत ग्रन्थान्नैवाभ्यसेत् बहून् न व्याख्यामुपजीवेत नारम्भान्नारभेत् क्वचित् न यतेराश्रमः प्रायो धर्महेतुर्महात्मनः शान्तस्य समचित्तस्य बिभ्र्यादुत वा त्यजेत् अव्यक्तलिङ्गो व्यक्तार्थो मनीष्युन्मत्तबालवत् कविर्मूकवदात्मानमदृश्यो दर्शयेन्द्रणाम् अत्राप्युदाहरन्तीममितिहासं पुरातनम् प्रह्लादस्य च संवादं मुनेराजगरस्य च तं शयानन्धरोपस्थे कावेर्यां सह्यसानुनी रजस्वलैस्तनूदेशैर्निगूढामलतेजसम् ददर्शलोकान् विचरन् लोकतत्त्वविवित्सया वृतो मात्यैः कतिपयैः प्रह्लादो भगवत्प्रियः कर्मणा कृतिभिर्वाचा लिङ्गैर्वर्णाश्रमादिभिः नाविन्दत जनोऽयं वै सोऽसाविति न वेति च तन्नत्वाभ्यर्च्य विधिवत् पादयोः शिरसा स्पृशन् विवित्सुरिदमप्राक्षीन्महाभागवतोऽसुरः प्रह्लाद उवाच बिभर्षिकायं पीवानं सोद्यमो भोगवान् यथा वित्तन्नैवाद्य भवतो भोगो वित्तवतामिह भोगिनां खलु देहोऽयं पीवा भवति नान्यथा न ते शयानस्य निरुद्यमस्य ब्रह्मन्निहार्थो यत एव भोगाः अभोगिनो यन्तव विप्रदेहः पीवा यतस्तद्वदनः क्षमञ्चेत् कविः कल्पो निपुणदृक्चित्रप्रियकथः समः लोकस्य कुर्वतः कर्मशेषे न द्वेक्षिणौ शिवा नारद उवाच स इत्थं दैत्यपतिना परिपृष्टो महामुनिः स्मयमानस्तमभ्याह तद्वागमृतयन्त्रितः ब्राह्मण उवाच वेदेदमसुरश्रेष्ठ भवान्नन्वार्यसम्मतः ईहो परमयोर्नॄणां पदमध्यात्मचक्षुषा यस्य नारायणो देवो भगवान् हृद्गतः सदा भक्त्या केवलयाश्लिष्टो धुनोति ध्वान्तमर्कवत् अथापि ब्रूमहे प्रश्नान् तव राजन् यथा श्रुतम् सम्भाषणीयो हि भवानात्मनः शुद्धिमिच्छता तृष्णया भववाहिन्या ग्राम्यकामैरपूर्णया कर्माणि कार्यमाणो हन्नानायोनिषु योजितः यदृच्छया लोकमिमं प्रापितः कर्मभिर्भ्रमन् स्वर्गापवर्गयोर्द्वारं तिरश्चां पुनरस्य च अत्रापि दम्पतीनां च सुखायान्यापनुत्तये कर्माणि कुर्वतान् दृष्ट्वा निवृत्तोऽस्मि विपर्ययम् सुखमस्यात्मनो रूपं सर्वेहोपरतेर्हि यत् मनस्संस्पर्शजान् दृष्ट्वा भोगान् शस्तान्न संविशेत् इत्येतदात्मनः स्वार्थं सन्तं विस्मृत्य वै पुमान् विचित्रामसति द्वैते घोरामाप्नोति संसृतिम् जलं तदुद्भवैश्छन्नं हित्वाग्न्यो जलकाम्यया मृगतृष्णामुपाधावेत्तथान्यत्रार्थदृक् स्वतः देहादिभिर्देवतन्त्रैरात्मनः सुखमीहतः दुःखात्ययं वानीशस्य क्रियामोघाः कृताः
आध्यात्मिकादिभिर्दुःखैरविमुक्तस्य कर्हिचित् मर्त्यस्य कृच्छ्रोपनतैरर्थैः कामैः क्रियेत किम् पश्यामि धनिनां क्लेशं लुब्धानामजितात्मनां भयादलब्धनिद्राणां सर्वतोऽपि विशङ्किनाम् राजतश्चोरतः शत्रोः स्वजनात् पशुपक्षितः अर्थिभ्यः कालतः स्वस्मात् नित्यं प्राणार्थवद्भयम् शोकमोहभयक्रोधा रागक्लैब्यश्रमादयः यन्मूलास्युर्नृणाञ्जह्यात् स्पृहां प्राणार्थयोर्बुधः मधुकारमहासर्पौ लोकेऽस्मिन्नो गुरुत्तमौ वैराग्यं परितोषं च प्राप्ता यच्छिक्षया वयम् विरागः सर्वकामेभ्यः शिक्षितो मे मधुव्रतात् कृच्छ्राप्तं मधु तद्वित्तं हत्वाप्यन्यो हरेत्पतिम् अनीहः परितुष्टात्मा यदृच्छोपनतादहम् नो चेच्छये बह्वः निमहाहिरिव सत्त्ववान् क्वचिदल्पं क्वचिद्भूरि भुञ्जेन्नं साध्वसाधु वा क्वचिद्भूरि गुणोपेतं गुणहीनमुत क्वचित् श्रद्धयोपहृतं क्वापि कदाचिन्मानवर्जितम् भुञ्जे भुक्त्वाथ कस्मिंश्चिद्दिवानक्तं यदृच्छया क्षौमन्दुकूलमजिनं चीरं वल्कलमेव वा वसेन्यदपि सम्प्राप्तं दिष्टभुक्तुष्टधीरहम् क्वचिच्छये धरोपस्थे तृणपर्णाश्मभस्मसु क्वचित्प्रासादपर्यङ्के कशिपौ वा परेच्छया क्वचित् स्नातोऽनुलिप्ताङ्गः सुवासास्रगलङ्कृतः रथे भाश्वैश्चरे क्वापि दिग्वासाग्रहवत् क्वचित् नाहन्निन्दे च न स्तौमि स्वभावविषमञ्जनम् एतेषां श्रेय आशासे उतैकात्म्यं महात्मनि विकल्पं जुहुयाच्चित्ते तन्मनस्यर्थविभ्रमे मनोवैकारिके हुत्वा मायायां वैजुहोत्यमुम् आत्मानुभूतौ तां मायां जुहुयात् सत्यदृङ्मुनिः ततो निरीहो विरमेत् स्वानुभूत्यात्मनि स्थितः स्वात्मवृत्तं मयेत्थन्ते सुगुप्तमनुवर्णितम् व्यपेतं लोकशास्त्राभ्यां भवान् हि भगवत्प्रियः नारद उवाच धर्मं पारमहंस्यं वै मुनेः श्रुत्वा सुरेश्वरः पूजयित्वा ततः प्रीतः आमन्त्र्य प्रययौ गृहान् युधिष्ठिर उवाच गृहस्थ एतां पदवीं विधिना येन चाञ्जसा यायाद्देवऋषे ब्रूहि मादृशो गृहमूढधीः नारद उवाच साधु पृष्टं महाभागलोकानामनुगृह्णता तत्त्वेन तदहं वक्ष्ये नैष्कर्म्यं येन कर्मणाम् गृहेष्वस्थितो राजन् क्रियाः कुर्वन् गृहोचिताः वासुदेवार्पणं साक्षादुपासीत महामुनीन् शृण्वन् भगवतो भीक्ष्णमवतारकथामृतम् श्रद्दधानो यथा कालमुपशान्तजनादृतम् तत्सङ्गाच्छनकैः सङ्गमात्मजायात्मजादिषु विमुञ्चेन्मुञ्चमानेषु स्वयं स्वप्नवदुत्थितः यावदर्थ उपासीनो देहे गेहे च पण्डितः विरक्तो रक्तवत्तत्र नृलोके नरतान्यसेत् ज्ञातयः पितरौ पुत्रा भ्रातरः सुहृदो परे यद्वदन्ति यदिच्छन्ति अनुमोदेत निर्ममः दिव्यं भौमं चान्तरिक्षं वित्तमच्युतनिर्मितम् तत्सर्वमुपभुञ्जीरन्न स्वीकुर्यात् स्वतो बुधः यावद्भ्रियेत जठरं तावत् स्वत्वं हि देहिनाम् अधिकं योऽभिमन्येत सस्तेनो दण्डमर्हति नृगोखराश्वमर्कांस्तु सरीसृपविमक्षिकान् आत्मनः पुत्रवत् पश्येत्तैरेषामन्तरं कियत् त्रिवर्गन्नातिकृच्छ्रेण भजेत गृहमेध्यपि
यथा देशं यथा कालं यावद्दैवोपपादितम् आश्वाघान्ते वसायिभ्यः कामान् संविभजेद्यथा आप्त्वैतान् महतोदारान् नृणां सत्त्वग्रहो यतः जह्याद्यदर्थे स्वान् प्राणान् हन्याद्वा पितरं गुरुम् तस्यां स्वत्वं स्त्रियान् जह्याद्यस्तेन ह्यजितो जितः कृमिविड्भस्मनिष्ठान्तं क्वेदं तुच्छं कलेवरम् क्व तदीयरतिर्भार्या क्वायमात्मा नभश्छदिः सिद्धैर्यज्ञावशिष्टार्थैः कल्पयेद्वृत्तिमात्मनः शेषे स्वत्वं त्यजेत् प्राज्ञः पदवीं महतामियात् देवान् ऋषींश्च भूतानि पितॄनात्मानमन्वहम् स्ववृत्त्यागतवित्तेन यजेत पुरुषं पृथक् यर्ह्यात्मनोऽधिकारोऽस्ति सर्वास्युर्यज्ञसम्पदः वैतानिकेन विधिना अग्निहोत्रादिना यजेत् न ह्यग्निमुखतोऽयं वै भगवान् सर्वयज्ञभुक् इज्येत हविषा राजन् यथा विप्रमुखे हुतैः तस्माद्ब्राह्मणदेवेषु मर्त्यादिषु यथार्हतः तैस्तैः कामैर्यजेदेनं क्षेत्रज्ञं ब्राह्मणाननम् कुर्यादपरपक्षीयं मासि प्रोष्ठपदे द्विजः श्राद्धं पित्रोर्यथा वित्तं तद्बन्धूनां च वित्तवान् अयने विषुवे कुह्वां व्यतीपाते दिनक्षये चन्द्रादित्योपरागे च द्वादश्यां श्रवणेषु च तृतीयायां शुक्लपक्षे नवम्यामथ कार्तिके चतसृष्वप्यष्टकासु हेमन्ते शिशिरे तथा माघे च सितसप्तम्यां मघाराकासमागमे राकया वानुमत्या वा मासर्क्षाणि युतान्यपि द्वादश्यामनुराधा स्यात् श्रवणस्तिस्र उत्तराः तिसृष्वेकादशी चासु जन्मर्क्षं सौम्ययोगयुक् त एते श्रेयसः काला नृणां श्रेयो विवर्धनाः कुर्यात् सर्वात्मनैतेषु श्रेयो मोघं तदायुषः येषु स्नानं जपो होमो व्रतं देवद्विजार्चनम् पितृदेवनृभूतेभ्यो यद्दत्तं तद्ध्यनश्वरम् संस्कारकालो जायाया अपत्यस्यात्मनस्तथा प्रेतसंस्था मृताश्च कर्मण्यभ्युदये नृप अथ देशान् प्रवक्ष्यामि धर्मादिश्रेय आवहान् स वै पुण्यतमो देशः सत्पात्रं यत्र लभ्यते विश्वं भागवतो यत्र जगदेतच्चराचरम् यत्र ह ब्राह्मणकुलं तपो विद्यादयान्वितम् यत्र यत्र हरेरर्चा स देशः श्रेयसां पदम् यत्र गङ्गादयो नद्यः पुराणेषु च विश्रुताः सरांसि पुष्करादीनि क्षेत्राण्यर्हाश्रितान्युत कुरुक्षेत्रं गयशिरः प्रयागः पुलहाश्रमः नैमिषं फल्गुनं सेतुः प्रभासोऽथ कुशस्थली वाराणसी मधुपुरी पम्पा बिन्दुसरस्तथा नारायणाश्रमो नन्दा सीतारामाश्रमादयः सर्वे कुलाचला राजन्महेन्द्रमलयादयः एते पुण्यतमा देशा हरेरर्चाश्रिताः पुनः एतान् देशान् निषेवेत श्रेयस्कामो ह्यभीक्ष्णशः धर्मो ह्यत्रोदितः पुंसां सहस्राधिफलोदयः पात्रं चात्र निरुक्तं वै कविभिः पात्रवित्तमैः हरिरेवैक उर्वीशयन्मयं च चराचरम् देवर्ष्यर्हत्सु वै सत्सु तत्र ब्रह्मात्मजादिषु राजन्यदग्रपूजायां मतः पात्रतयाच्युतः जीवराशिभिराकीर्ण आण्डकोशाङ्घ्रिपो महान् तन्मूलत्वादच्युतेज्या सर्वजीवात्मतर्पणम् पुराण्यनेन सृष्टानि नृतिर्यगृषिदेवताः शेते जीवेन रूपेण पुरेषु पुरुषो ह्यसौ
तेष्वीशो भगवान् राजन् तारतम्येन वर्तते। तस्मात् पात्रं हि पुरुषो यावानात्मा यथेयते। दृष्ट्वा तेषां मिथो नॄणामवज्ञामात्मनो नृप। त्रेतादिषु हरेरर्चा क्रियायै कविभिः कृता। ततोऽर्चायां हरिं केचिच्छ्रद्धया च सपर्यया उपासते उपासाहिनार्थदा पुरुषद्विषाम्। पुरुषेष्वपि राजेन्द्रसुपात्रं ब्राह्मणं विदुः। तपसा विद्यया तुष्ट्या धत्ते वेदं हरेस्तनुम्। तन्वोऽस्य ब्राह्मणा राजन् कृष्णस्य जगदात्मनः। पुनन्तः पादरजसा त्रिलोकीन् दैवतं महत्। नारद उवाच कर्मनिष्ठा द्विजाः केचित्तपोनिष्ठा नृपापरे। स्वाध्यायेऽन्ये प्रवचने अन्ये च ज्ञानयोगयोः। ज्ञाननिष्ठा यदेयानि कव्यान्यानन्त्यमिच्छता। दैवे च तदभावे स्यादितरेभ्यो यथार्हतः। द्वौ दैवे पितृकार्ये त्रीनेकैकमुभयत्र वा। भोजयेत् सुसमृद्धोऽपि श्राद्धे कुर्यान्न विस्तरम्। देशकालोचितश्रद्धा द्रव्यपात्रार्हणानि च सम्यग् भवन्ति नैतानि विस्तरात् स्वजनार्पणात्। देशे काले च सम्प्राप्तमुत्पन्नं हरिदैवतम्। श्रद्धया विधिवत्पात्रे न्यस्तं कामधुगक्षयम्। देवर्षिपितृभूतेभ्य आत्मने स्वजनाय च अन्नं संविभजं पश्येत् सर्वतः पुरुषात्मकम्। न दद्यादामिषं श्राद्धे न चाद्याद्धर्मतत्त्ववित्। मुनीनां स्यात् परा प्रीतिर्यथा न पशुहिंसया। नैतादृशः परो धर्मो नृणां सद्धर्ममिच्छताम्। न्यासो दण्डस्य भूतेषु मनोवाक्कायजस्य यः। एके कर्ममयान् यज्ञान् ज्ञानिनो यज्ञवित्तमाः। आत्मसंयमनेनीहा जुह्वति ज्ञानदीपिते। द्रव्ययज्ञैर्यक्ष्यमाणं दृष्ट्वा भूतानि बिभ्यति। एष मा करुणो हन्यादतज्ञो ह्यसुतृध्रुवम्। तस्माद्दैवोपपन्नेन मुन्यन्नेनैव धर्मवित्। सन्तुष्टो हरः कुर्यान्नित्यनैमित्तिकाः क्रियाः। विधर्मः परधर्मश्च आभास उपमाच्छलः। अधर्मशाखाः पञ्चेमा धर्मज्ञो धर्मवत्यजेत्। धर्मबाधो विधर्मः स्यात् परधर्मोऽन्यचोदितः। उपधर्मस्तु पाखण्डो दम्भो वा धर्मभिच्छलः। यस्त्विच्छया कृतः पुंभिराभासो ह्याश्रमः पृथक्। स्वभावविहितो धर्मः कल्प्यते स्योपशान्तये। धर्मार्थमपि नेहेत यात्रार्थं वा धनो धनम्। अनीहानीहमानस्य महाहेरिव वृत्तिदा। सन्तुष्टस्य निरेहस्य स्वात्मा रामस्य यत्सुखम्। कुतस्तत्कामलोभेन धावतोऽर्थे हयादिशः। सदा सन्तुष्टमनसः सर्वाः सुखमया दिशः। शर्कराकण्टकादिभ्यो यथोपानट्पदः शिवम्। सन्तुष्टः केन वा राजन्न वर्तेतापि वारिणा। औपस्थ्यजैव्यकार्पण्याद् गृहपालायते जनः। असन्तुष्टस्य विप्रस्य तेजो विद्यातपो यशः। स्रवतीन्द्रियलौल्येन ज्ञानं चैवावकीर्यते। कामस्यान्तं हि क्षुत्रुभ्यां क्रोधस्यैतत्फलोदयात्। जनो याति न लोभस्य जित्वा भुक्त्वा दिशो भुवः। पण्डिता बहवो राजन् बहुज्ञाः संशयच्छिदः। सदसस्पतयोऽप्येके असन्तोषात् पतन्त्यधः। असङ्कल्पाज्जयेत् कामान् क्रोधं कामविवर्जनात्। अर्थानर्थेक्षया लोभं भयं तत्त्वावमर्शनात्। आन्वीक्षिक्याशोकमोहौ दम्भं महदुपाश्रयात्।
योगान्तरायान्मौनेन हिंसां कायाद्यनीहया कृपया भूतजन् दुःखं दैवं जह्यात् समाधिना आत्मजं योगवीर्येण निद्रां सत्त्वनिषेवया रजस्तमश्च सत्त्वेन सत्त्वं चोपशमेन च एतत् सर्वं गुरौ भक्त्या पुरुषो मनसा जययेत् यस्य साक्षात् भगवति ज्ञानदीपप्रदे गुरौ अभिसन्धिश्रुतं तस्य सर्वं कुञ्जरशौचवत् एष वै भगवान् साक्षात् प्रधानपुरुषेश्वरः योगेश्वरैर्विमृग्याङ्घ्रिर्लोकोऽयं मन्यते नरम् षड्वर्गसंयमैकान्ताः सर्वा निगमचोदनाः तदन्ता यदि नो योगमावहेयुः श्रमावहाः यथा वार्तादयो विद्याः पुंसः स्वार्थं न बिभ्रति अनर्थाय भवेयुश्च पूर्तमिष्टं तथा सतः यश्चित्तविजयेच्छुः स्यान्निस्सङ्गो निष्परिग्रहः एको विविक्तशरणो भिक्षुर्भैक्ष्यमिताशनः शुचौ देशे समे राजन्नास्थाप्यासनमात्मनः स्थिरं सुखं समं तस्मिन्नासीतरज्वङ्गवोमिति प्राणापानौ सन्निरुन्ध्यात् पूरकुम्भकरे चकैः यावन्मनस्त्यजेत् कामान् स्वनासाग्रनिरीक्षणः यतो यतो निस्सरति मनः कामहतं भ्रमत् ततस्तत उपाहृत्य हृदि रुन्ध्याच्छनैर्बुधः एवमभ्यसतश्चित्तं कालेनाल्पीयसा मुनेः अविषण्णं च निर्वाणं यात्यनिन्धनवह्निवत् कामादिभिरनाविद्धं प्रशान्ताखिलवृत्तियत् चित्तं ब्रह्मसुखस्पृष्टं नैवोत्तिष्ठेत कर्हिचित् यः प्रव्रज्य गृहात् पूर्वं त्रिवर्गावपनात् पुनः यदा सेवेत तान् भिक्षुः स पापो निरपत्रपः यस्य देहः स्मृतो नात्मा मर्त्यो विट्कृमिभस्मवत् तमेव स्वात्मसात् कृत्वा श्लाघयन्ति ह्यसत्तमाः गृहस्थस्य क्रियात्यागो व्रतत्यागो वटोरपि तपस्विनो ग्रामसेवा भिक्षोरिन्द्रियलौल्यता आश्रमापसदाह्येते खल्वाश्रमविडम्बिनः देवमाया विमूढांस्तानुपेक्षेतानुकम्पया आत्मानं चेद्विजानीयादेवं ज्ञानधृताशयः किमिच्छन् कस्य वा हेतोर्देहं पुष्णाति लम्पटः आहुः शरीरं रथमिन्द्रियाणि हयानभीषुं मन इन्द्रियेशम् वर्त्मानि मात्राधिषणाञ्च सूतं सत्त्वं बृहद्बन्धुरमीशधाम अक्षन्दशप्राणमधर्मधर्मौ चक्रेऽभिमानं रथिनं च जीवम् धनुर्हितस्य प्रणवं पठन्ति शरन्तु जीवं परमेव लक्ष्यम् रागो द्वेषश्च लोभश्च शोकमोहौ भयं मदः मानोऽभिमानोऽसूया च माया हिंसा च मत्सरः रजः प्रमादः क्षुन्निद्रा शत्रवस्त्वेव मादयः रजस्तमः प्रकृतयः सत्त्वप्रकृतयः क्वचित् यावन्नृकाय रथमात्मवशोपकल्पन् धत्ते गरिष्ठचरणार्चनया निशातम् ज्ञानासिमच्युतबलं दधदस्तशत्रुः स्वाराज्यतुष्ट उपशान्त इदं विजह्यात् नो चेत् प्रमत्तमसदिन्द्रियवाजिसूतानि त्वोत्पथं विषयदस्युषु निक्षिपन्ति ते दस्यवः सहयसूतममुन्तमोऽन्धे संसारकूप उरुमृत्युभये क्षिपन्ति प्रवृत्तं च निवृत्तं च द्विविधं कर्म वैदिकम् आवर्तते प्रवृत्तेन निवृत्तेनाश्नुते मृतम् हिंस्रन्द्रव्यमयं काम्यमग्निहोत्राद्यशान्तिदम् दर्शश्च पूर्णमासश्च चातुर्मास्यः पशुः पुनः एतदिष्टं प्रवृत्ताख्यं हुतं प्रहुतमेव च पूर्तं सुरालया रामकूपाजीव्यादिलक्षणम् द्रव्यमूष्मविपाकश्च धूमो रात्रिरपक्षयः अयनं दक्षिणं सोमो दर्श ओषधिविरुधः
अन्नं रेत इति क्ष्मेष पितृयानं पुनर्भवः एकैकश्येनानुपूर्व्याद्भूत्वा भूत्वेह जायते निषेकादिश्मशानान्तैः संस्कारैः संस्कृतो द्विजः इन्द्रियेषु क्रियायज्ञान् ज्ञानदीपेषु जुह्वति इन्द्रियाणि मनस्येवं वाचि वैकारिकं मनः तान्तु वर्णसमाम्नाये तमोङ्कारे स्वरे न्यसेत् ओङ्कारं बिन्दुनादेतु तन्तु प्राणे महत्यमुम् अग्निः सूर्यो दिवा वायुः शुक्लो राकोत्तरस्वराट् विश्वोऽथ तैजसः प्राज्ञस्तुर्य आत्मा समन्वयः देवयानमिदं प्राहुर्भूत्वा भूत्वानुपूर्वशः आत्मयाज्युपशान्तात्मा ह्यात्मस्थो न निवर्तते य एते पितृदेवानामयने देवनिर्मिते शास्त्रेण चक्षुषा वेदजनस्थोऽपि न मुह्यति आदावन्ते जनानाशं बहिरन्तः परावरम् ज्ञानं ज्ञेयं वचो वाच्यं तमो ज्योतिश्च तत्स्वयम् अबाधितोऽपि ह्याभासो यथा वस्तुतया स्मृतः दुर्घटत्वादैन्द्रियकं तद्वदर्थविकल्पितम् क्षित्यादीनाम् इहार्थानां छाया न कतमापि हि न सङ्घातो विकारोऽपि न पृथन्नान्वितोऽपि वा धातवो वयवित्वाच्च तन्मात्रावयवैर्विना न स्युर्ह्यसत्यवयविन्यासन्नावयवा इव स्यात्सादृश्यभ्रमस्तावद्विकल्पे सति वस्तुनः जाग्रत्स्वप्नौ यथा स्वप्ने तथा विधिनिषेधता भावाद्वैतं क्रियाद्वैतं द्रव्याद्वैतं तथात्मनः वर्तयन् स्वानुभूत्येह त्रीन् स्वप्नान् धुनुते मुनिः कार्यकारणवस्त्वैक्यदर्शनं पटतन्तुवत् अवस्तुत्वाद्विकल्पस्य भावाद्वैतं तदुच्यते यद्ब्रह्मणि परे साक्षात् सर्वकर्मसमर्पणम् मनोवाक्तनुभिः पार्थक्रियाद्वैतं तदुच्यते आत्मजाया सुतादीनामन्येषां सर्वदेहिनां यच्चार्थकामयोरैक्यं द्रव्याद्वैतं तदुच्यते यद्यस्य वा निषिद्धं स्याद्येन यत्र यतो नृप स तेनेहेतकर्माणि नरो नान्यैरनापदि एतैरन्यैश्च वेदोक्तैर्वर्तमानः स्वकर्मभिः गृहेऽप्यस्य गतिं व्यायाद्राजंस्तद्भक्तिभाङ् नरः यथा हि यूयन् नृपदेवदुस्त्यजादापद्गणादुत्तरिता ननु प्रभो यत्पादपङ्केरुहसेवया भवानहर्षीन्निर्जितदिग्गजः क्रतुम् अहं पुरा भवं कश्चिद्गन्धर्व उपबर्हणः नाम्नातीते महाकल्पे गन्धर्वाणां सुसम्मतः रूपपेशलमाधुर्यसौगन्ध्यप्रियदर्शनः स्त्रीणां प्रियतमो नित्यं मत्तस्तत्पुरलम्पटः एकदा देवसत्रे तु गन्धर्वाप्सरसाङ्गणाः उपहूता विश्वसृग्भिर्हरिगाथोपगायने अगायन्तद्विदित्वाहं स्त्रीभिः परिवृतो गतः ज्ञात्वा विश्वसृजस्तन्मे हेलनं शेपुरोजसा या हि त्वं शूद्रतामाशु नष्टश्रीः कृतहेलनः तावद्दास्यामहं जज्ञे तत्रापि ब्रह्मवादिनां शुश्रूषयानुषङ्गेण प्राप्तोऽहं ब्रह्मपुत्रताम् धर्मस्ते गृहमेधीयो वर्णितः पापनाशनः गृहस्थो येन पदवीमञ्जसान्यासिनामियात् यूयनृलोके बत भूरिभागालोकं पुनाना मुनयोऽभियान्ति येषां गृहानावसतीति साक्षाद्गूढं परं ब्रह्म मनुष्यलिङ्गम् स वा अयं ब्रह्म महद्विमृग्यं कैवल्यनिर्वाणसुखानुभूतिः प्रियः सुहृद्वः खलु मातुलेय आत्मार्हणीयो विधिकृद्गुरुश्च
न यस्य साक्षाद्भवपद्मजादिभिरूपं धिया वस्तुतयोपवर्णितम् मौनेन भक्त्योपशमेन पूजितः प्रसीदतामेष स सात्वतां पतिः। श्रीशुक उवाच इति देवर्षिणा प्रोक्तं निशम्य भरतर्षभः पूजया सा स सुप्रीतः कृष्णं च प्रेमविह्वलः कृष्णपार्थावुपामन्त्र्य पूजितः प्रययौ मुनिः श्रुत्वा कृष्णं परं ब्रह्म पार्थाः परमविस्मिताः इति दाक्षायणीनान्ते पृथग्वंशाः प्रकीर्तिताः देवासुरमनुष्याद्या लोका यत्र चराचराः